अबालवद्बालदिवाकरप्रभ करोत्ययं कर्म महान् महाबल न चास्य सर्वाः कर्मशोभिनः प्रमापने मे मदित्र जायते अयं महात्मा च महांश वीर्यद समाहितश्चाति सहश्च संयुगे असंशयं कर्म गुणोदयादयं सनागयच्चैर्मुनिभिश्च पूजितः पराक्रमोत्साहविवृद्धमानसः समीक्षते मां प्रमुखागदस्थितः पराक्रमोह यस्य मनांसि कम्पयेत् सुरासुराणाभि शीघ्रगामिनः न कल्यवयं न बिभाविवेदुपेक्षितः पराक्रमो हयस्य रणे विवर्धते प्रमाणपं द्ववेव मामस्य रोचते न वर्धमानो अनिरुद्वेषितं क्षम इति प्रवेगं तु परस्य तर्कयन् स्वकर्मयोगं च विधाय वीर्यवान्।